हरिः ॐ उद्बुद्धस्वाग्ने प्रतिजागृहीत्वमिष्टापूर्ते सद्गुंसृजेथामयञ्च अस्मिन् सदस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत यं ब्रह्मा वरुणेन्द्ररुद्रमरुतस्तुन्वन्ति दिव्यैस्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्दन्न विदुःसुराः सुरगणा देवाय तस्मै नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि अक्षन्नमि मदन्तैषवप्रिया अधूखद हस्तोखद स्वभानवो विप्रानविष्ठयामतीजोजान् विन्द्रते हरि अक्षतां समर्पयामि अहिरिव भोगैः वर्जेति बाहुञ्जायाहेतिं परिबाधमानः हस्तगतो विश्वावयोना निविद्वान् पुमान् पुमाग्गुसम् परिपाद विश्वतः हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भवपुष्पाणि समर्पयामि सेवन्तिकावकुलचम्बकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिः स्वां पूजयामि जगदीश्वर मे प्रसीद ऋतुकालोद्भवपुष्पाणि समर्पयामि सायङ्काले नैवेद्यः